ॐ श्रीं ह्रीं क्लीं गं गणपतये नमः सर्वजनं मे शमो नय स्वाह ॐ ऐं श्रीं श्रीं श्रीमात्रे नमः शिवजगैकरूपिण्यै नमः शिवाय भौं हों भौं वौं श्रीगुरुभ्यो नमः मुगलचर्लवेणुगोपालदत्तात्रेयस्वामिने नमः ॐ ॐ श्रां हं शां ऐं ॐ नमः शिवाय वेणुदत्तात्रेय नमः ॐ महेन्द्रभ्रं श्रीं वेणुदत्तलक्ष्मीदेवजै नमो ह्रीं रौं ह्रीं रौं विष्णुशक्तये नमः कमलालश्रीमेचक्रमा नमः ॐ श्रीमात्रे नमः ॐ श्रीकामाक्षीदेवजै नमः श्रीकामाक्षीस्तोत्रं परमाचार्यकृतम् மங்களச்சரணவதனே மங்களதாயமா மங்களச்சரண மங்களவதனே மங்களதாயமாஜன குரு குரு கல்யாணம் குஞ்சரி ஜனனி காமா गुरु गुह जननी कल्याण कुलजरी जननी काम हिमागर तनय निलये सज्जन सदये ये काम गुरु गुह जननी कल्याण कुंजरी जननी काम ग्रह नुतचरणे ग्रह सुतदायिनी नव नव भवते कामाचे गुरु गुह जननी कुरु कल्याणम पुंजरी जननी काम शिव मुख विनुते भव सुखदाइन नव नव भवते कामाचे गुरुगुह गुह जननी कुरु कल्याणम कुंजर जननी कामाक्षी भक्त सुमान सताप विनाशिनी मंगल दायिनी कामाक्षी गुरु गुह जननी गुरु कल्याण कुंजर जननी कामाक्षी के नो पंचवाक्य देवी पराशक्ति कामाक्षी कुंजरी जननी काम परिव जाए पर मुनिभाव्ये अखिलांडेश्वरी कामी गुरु गुहजननी का का गुरु कल्याण कुंजरी जननी, जननी कामची హరిద్ర మండల వాసిని నిత్య మంగళదాయని కామాక్షి హరిద్రామండలవాసి నియని కామాచి గురి కామాటే పుంజరి జనని కామాక్షి ఇది పరమాచార్య శ్రీ కామాక్షి స్తోత్రం భాగం कम्बोर्णम् कामाक्षि स्तोत्रम् रिण्डवभागम् अद्य करिष्ये नमः कामाक्षि स्तोत्रम् रिण्डवभागम् अद्य नमः काञ्चीनोपुररत् टस्येयूरघारोजला काश्मीरारुणकुकुचा कस्तूरी का चच्चिता कलाराचित कलगोजल मुखे कारुण्यकोलिनी काी कल्पलतिका कल काीपुरी देवता कामारोधिमयं कमलभूषेव्यां रमाराधिता कन्दर्पादि कन्दर्पादिकदर्पा दानविलसत्सौन्दर्य दीपाङ्कुरां कीरालापविनोदिनीं भगवतीं काम्यप्रदानौरता

ल्पलतिका काञ्चीपुरी देवतां विष्णुब्रह्ममुखामलेन्द्रपरिषत्कोटीरपीठस्थलां लाक्षारञ्जितपादपद्मजुगलां राघेन्दुबिम्बाननां वेदान्तागमवेद्य

रितां दृष्टिप्रमोदाे कलया विकल्पलतिकां काञ्चीपुरी देवताम् आधारादिसमस्तचक्रनलयामाद्यन्तशूमा उमाकाशादि समस्तभूत

रुचिमन्त्रमूर्तिनिमहाकारामशेषात्मिकां ब्रह्मानन्दरसानुभूतमहितां ब्रह्मप्रियं वादिनीं कमाक्षीं कलयामि कल्पलतिकां काचीपुरी देवतां सिद्धानन्दजनस्य चिन्मय महायोगिभिः माया निश्व विमोहिनी मधुमतेम जाये ब्राह्मणी येयां किन्नर सिद्ध चरण सदा योगभिः कामार्थे कलायामि कल्पलचितां कांखी देवतां कामारितामां कमल आसनस्थाम् काम्यप्रदां तंकण वासां कनकप्रभासां कामाक्षिदेवीं कलयामि चित्ते इति कामाक्षीस्तोत्रं रण्डवभागं सम्पूर्णम् कामाक्षी श्रीकामाक्षीस्तोत्रम् मूढव भागं ब्रह्मकृतम् ब्रह्मवाच जय जय जेवी जगन्ना जय सुंदरी जय श्रीनाद सह जय जय श्री सर्वमंगले जय श्री करुणाराजे जय श्रृंगारनायि नायिके जय जये, जये, जये सिद्धेशी जय योगींद्र वीते जय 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 जगदंबा नित्यरूपे जय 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 शनु तलुका सुख्या दात्री जय जय यीशु कीर्तनीय जय जय जयंकर कामवामनित्री जगत जन्मस्थितेश्वर सप्तपिधान उपद्रगान मोहो

न शास्त्रैर्ण च योगिभिः मेद्याया च स्वसंवेद्या तस्यै देव्यै नवोन्नवः रगस्याम्नाय वेदान्तैस्तिद्विर्मुनीश्वरैः परं ब्रह्मेति याख्याता तस्यै देव्यै नमो नमः हृदयस्तापि सर्वेषाम्

जलत्यग्निस्तपत्यर्को वाचक्तिस्वरूपायै तस्यै देव्यै नुकुन्दुकम् यन्मयं मुनयः प्राहुस्तस्यै देव्येन शिवशक्तेश्वराश्च सदाशिव

ऐं क्रीं सौरिति यां वदन्ति मुनयस्तत्त्वार्थरूपं परां वाचामादिमकारणं हृदि सदा ध्यायन्ति यां योगिनः बालां फालविलोचनां नवजपावन्नां सुषुम्नाश्रितां अमाक्षिं कलितावतं प्रभुभगां वन्दे

ओङ्काराङ्गणदीपिता उपनिषत्प्रासादपासाद पारावचन्द्रिकामधतप्रभां पञ्ची पक्षण सप्रभां सुण्यकल्लोलिनीं कामाक्षे शिव कामराजमयिषे वन्दे महेशप्रिया हिङ्कारात्मकवन्दमात्रपटनादयेन्द्रि श्रियं सम्पतीं हिन्मात्राम्भुवनेश्वरे मनुदिनं भिक्षाप्रधानक्षमां विश्वाघौ निवारिणीं विमलिनीं विश्वं भरं मातृपाम् अवाचीं परिपूर्णचन्द्रवदनां वन्दे महेशप्रियां चित्रयां वदन्ति मुनयत्

ओम श्री मात्रे नमः ओम श्री कामाक्षी देवी नमः ओम श्री कामाक्षी देवी नमः ओम श्री कामाक्षी देवी नमः लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ओम शांते शांति शांति स्वस्ति ई कामाक्षी स्तोत्रादनु వింటూ ఉన్నట్టయితే ఉదయం మధ్యాహ్నం సాయంత్రం వింటూ ఉన్నట్టయితే ఆ అమ్మ ఆశీర్వాదం సదన సదనాన వెల్లివిరుస్తుంది ఆయుర ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది సర్వకార్య సిద్ధి కలుగుతుంది శుభకార్యాలు జరుగుతాయి సర్వం మనోవంఛాపలసిద్ధిరస్తు శుభం భూజ